गोपाल सहस्रनाम स्तोत्र प्रारंभः। ओम क्लीं देवः कामदेवः कामबीज शिरोमणिः श्री गोपालो महीपालः सर्ववेदांग पारगः धरणीपालको धन्यः पुंडरीकः सनातनः गोपतिर्भूपति शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसु मत्स्यो भीमः कुहूभर्ता हर्ता वारः मूर्तिमान् नारायणो ऋषिकेशो गोविंदो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुख लोलाक्षः पुंडरीक शुभावः दुर्वासाः कपिलो भौमः सिन्धुसागर संगमः गोविंदो गोपतिर्गोत्रः कालिंदी प्रेम पूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नंदादि गोकुलत्राता दाता दारिद्र भंजनः सर्वमंगलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिंधुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलंकरहितश्चंद्रो बिंबाशो बिंब सत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलांबरो देवो हरि दुर्गम मर्दनः सहस्राक्ष पुरी भेत्ता महामारी विनाशनः शिवः शिवतमो भेता बलाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधि श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृंदापति कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियपति शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्त प्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधालिंगन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृंदापतिः कोशनिधिः कोकशोक विनाशकः चंद्रापतिश्चंद्रपतिश्चंड कोदंड भंजनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो चित्तक्रोधो मोहो मोहान्ध भंजनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली हेली हरधर प्रिया राधा मुखाब्ज मार्तंडो भास्करो रविजो विदुः विधि विधाता वरुणो वारुणी प्रिया रोहिणी हृदयानंदी वसुदेवात्मजो बली नीलांबरो रोहिणीयो जरासंधवधोमलः नागो नवाम्भो विरुदो वीरः वरदो बली गोपतो विजयी विद्वान् शिवीष्टः सनातनः परशुराम वचोग्राही वरग्राही श्रृगालः घोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी शस्त्राता जरा व्याधि विघातकः द्वारकावास तत्त्वज्ञो हुताशण वरप्रदः यमुना वेग संहारी नीलांबरधर प्रभु विभूषणासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामणीभूतो वमनो वमनारुहः यशोदानंदनः कर्ता यमलार्जुन मुक्तिदः गुरुखली महामानी नाम बद्धा वैष्णवी भक्तानुकारी भगवान केशवो चलधारकः एशिया मधुआ मोही वृषासुर विघातकः अघासुर विनाशी च पूतना मोक्षदायकः उपजा विनोदी भगवान् कंस मृत्युर्महामकी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कंदर्प कोटि लावण्यश्चंद्र कोटि सुशीतलः रवि कोटि प्रतीकाशो वायु कोटि महाबलः ब्रह्मा ब्रह्मांड कर्ता च कमला वांछित प्रदः कमला कमलाक्षश्च कमला मुखलोलुपः कमलाव्रतधारी च कमलाभः पुरंदरः सौभाग्याधिक चित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारी चक्षोभकारकः विश्वामित्र प्रियो दान्तो रामो राजीवलोचनः लंकाधिप कुलध्वंसी विभीषण वरप्रदः सीतानंद करो रामो वीरो वारिधि बंधनः करदूषण संहारी साकेत पुरवासनः चंद्रावली पति कूलः केशी कंसवधोमरः माधवो मधुआ माध्वी माध्वीको माधवो मधु मुंजाटवी गाहमानो धेनुकारिर्धरात्मजः वंशी वट विहारी च गोवर्धन वनाश्रयः तथा
पातालवनोद्देशी भाण्डीरवन शङ्खः गणावर्त कथाकारी वृषभाणु सुतापति राधा प्राण समो राधा वदनाब्ज मधुव्रतः गोपीरञ्जन दैवज्ञो लीला कमल पूजिता क्रीडा कमल संदोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुः कामः कामारि भक्तोऽयं पुराण पुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्म साक्षी च योगी दत्तवरो मुनिः विश्वः पर्वतो ग्रामो नदी पवन वल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहीलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृत जगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुनावरदाता च काश्यपस्य वरप्रदा शङ्खचूडवदुद्दामो गोपी रक्षण तत्परः पाञ्चजन्य करो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुन सखो विराधवदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसरो भामो भामको भ्रामको हरि सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्या प्रभु महाधनो महावीरो वनमाला विभूषणः तुलसीराम शोभाढ्यो जालन्धर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहामहेश्च वाडवो वडमालः दैत्यदर्प विनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो हरोदकः प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदामित्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयोऽमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णु जिष्णु श्रीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवो रामो बालो बालवराहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः भारतः पावनो हंसो हंसारूढो जगत्पति मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपि कालः काली दमनकारकः लज्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुन्दरः द्वादशारण्य संभोगी शेषनागफणालयः राम श्याम सुख श्रीधर श्रीपति श्रीनिधि हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपाली चित्तहर्ता च कर्ता संसार तारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर विधुर्दाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वणम्बणि वनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बकुष्ठ विनाशनः रुक्मिणी हरण प्रेम प्रेमी चन्द्रावलीपति श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वश्रेयसं शिवं भद्रं भावुकं भविकं शुभम् शुभात्मकः शुभः प्रशास्ता प्रशास्ता मेघनादः ब्रह्मण्य देवो दीनानाम् उद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णाकामी सदा कृष्ण समस्त प्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली कुक्कुली मार्गी शाकी वटः पिप्पलकः कृति कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधि समुद्रोद्धीरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः यो दिवो दिवसो दिव्यो भव्यो हानि भयावहः पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान विलासी साहसी सर्वी गर्वी गर्वित लोचनः मुरारिर्लोक धर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी याम विधायकः वंसुली पांसु पाण्डुरर्जुन
वल्लभः ललिता चंद्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बदराश्रयः पदरीवन सम्प्रीतो व्यासः सत्यवती सुतः अमरारी निहन्ता च सुधा सिन्धुर्विभूतयः चन्द्रो रविः शिवः शूली छक्री चैव गदाधरः श्रीकर्ता श्रीपति श्रीधर श्रीदेवो देवकी सुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणि कलापूर्णो वेद वेद्यो दयानिधि भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो नन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूर्तसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूप तत्परः ऋषिकेशः पीतवासो वसुदेव प्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणि सुविक्रमः अनिरुद्धश्चक्ररथः शारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः रेणुकासुरसङ्घातः पूतनाहिर्केसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभु प्राज्ञो प्रज्ञा स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः रात्रिपतिरमे आत्मा चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्र कीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहन विग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः पुल्लारविन्दनयनश्चारुरान्द्रनिशूदनः इन्दीवरदलश्यामो बरही बरहावतंसकः मुरलीनिर्दालादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः सुभ्रूयुगलः सुललाटकः अम्बुवीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः दीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्त जगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधा मन्मथवैभवः भुवनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणम् सृष्टिसंरक्षणोपाय क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेय प्रियो दैत्य भीकरश्चन्द्रशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मणीरमणः सत्यभामा जाम्बवती प्रियः मित्रवृन्दानाग्रजिजी लक्ष्मणः समुपासितः सुधाकरकुले जातोऽनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रा सूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीषु भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथ सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञ सर्वसुलभ सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभाव कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्ध सात्विक विग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्ति स्थिति संहार कारणं सर्वकारणं गम्भीर सर्वभावज्ञ सच्चिदानन्द विग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्ति प्रशमनो द्रौपदी मानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः ब्रह्मघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्म भक्तिप्रदो दिव्यः
कौरवान्वयनाशनः कौन्तेय प्रियबन्धुश्च पार्थस्यन्दन सारथी नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देव पूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्क शयनो वैनते रथो जयी अव्यात्मनैश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगिरत् पङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्ग फलप्रदः सुषुम्ना मार्ग सञ्चारी देहस्यान्तर संस्थितः देहेन्द्रिय मनः प्राण साक्षी चेतः प्रसादकः सूक्ष्म सर्वगतो देहि ज्ञान दर्पण गोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञ शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभु सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद समस्त भुवनाधारः समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्जितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्द घनीभूतो गोपवेशधरो हरे कलापकुसुमश्यामः कोमलः शान्त विग्रहः गोपाङ्गनाप्लुतो नन्तो वृन्दावन समाश्रयः वेणुवादनतः श्रेष्ठो देवानां हितकारकः बालक्रीडा समासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणि परञ्ज्योति पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटि महामन्त्र शेखरो देवशेखरः विज्ञान ज्ञान संधानस्तेजो राशिर्जगत्पतिः भक्तलोक प्रसन्नात्मा भक्तमन्दार विग्रह भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनाः पूज्यो भक्तलोक शिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताभौगनिकन्दन अपार करुणा सिन्धु भगवान् भक्त तत्परः अपार करुणा सिन्धु भगवान् भक्त तत्परः। जय जय श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम की जय जय। श्रितहारि